अथैकोनशततमः सर्गः। महोदरमहापार्श्वौ हतौ दृष्ट्वा स रावणः तस्मिंश्च निहते वीरे विरूपाक्षे महाबले आविवेश महान् क्रोधो रावणम् तु महामृधे सूतम् सञ्चोदयामास वाक्यम् चेदमुवाचः निहतानाममात्यानाम् रुद्धस्य नगरस्य च दुःखमेवापनेष्यामि हत्वा तौ रामलक्ष्मणौ रामवृक्षम् रणे हन्मि सीता पुष्पफलप्रदम् प्रशाखायस्य सुग्रीवो जाम्बवान् कुमुदो नलः द्विविदश्चैव मैन्दश्च अङ्गदो गन्धमादनः हनूमांश्च सुषेणश्च सर्वे च हरियूथपाः सदिशो दशघोषेण रथस्यातिरथो महान् नादयन् प्रययौ तूर्णम् राघवम् चाभ्यधावत पूरिता तेन शब्देन स नदी गिरिकानना सञ्चचालमही सर्वा त्रस्तसिंहमृगद्विजा तामसम् सुमहाघोरम् चकारास्त्रम् सुदारुणम् निर्ददाह कपीन् सर्वांस्ते प्रपेतुः समन्ततः उत्पपातरजो भूमौ तैर्भग्नैः सम्प्रधावितैः न हि तत्सहितुम् शेकुर्ब्रह्मणा निर्मितम् स्वयम् तान्यनीकान्यनेकानि रावणस्य शरोत्तमैः दृष्ट्वा भग्नानि शतशो राघवः पर्यवस्थितः ततो राक्षसशार्दूलो विद्राव्य हरिवाहिनीम् स ददर्श ततो रामम् तिष्ठन्तमपराजितम् लक्ष्मणेन सह भ्रात्रा विष्णुना वासवम् यथा आलिखन्तमिवाकाशमवष्टभ्य महद्धनुः पद्मपत्रविशालाक्षम् दीर्घबाहुमरिन्दमम् ततो रामो महातेजाः सौमित्रिसहितो बली वानरांश्चरणे भग्नानापतन्तम् च रावणम् समीक्ष्य राघवो हृष्टो मध्ये जग्राहकार्मुकम् विस्फारयितुमारेभे ततः स धनुरुत्तमम् महावेगम् महानादम् निर्भिन्दन्निव मेदिनीम् रावणस्य च बाणौघैरामविस्फारितेन च शब्देन राक्षसास्तेन पेतुश्च शतशस्तदा तयोः शरपथम् प्राप्य रावणो राजपुत्रयोः स बभौ च यथा राहुः समीपे शशिसूर्ययोः तमिच्छन् प्रथमम् योद्धुम् लक्ष्मणो निशितैः शरैः मुमोच धनुरायम्य शरानग्निशिखोपमान् तान्मुक्तमात्रानाकाशे लक्ष्मणेन धनुष्मता बाणान् बाणैर्महातेजा रावणः प्रत्यवारयत् एकमेकेन बाणेन त्रिभिस्त्रीम् दशभिर्दश लक्ष्मणस्य प्रचिच्छेददर्शयन् पाणिलाघवम् अभ्यतिक्रम्य सौमित्रिम् रावणः समितिञ्जयः आससादरणे रामम् स्थितम् शैलमिवापरम् स राघवम् समासाद्य क्रोधसंरक्तलोचनः व्यसृजच्छरवर्षाणि रावणो राक्षसेश्वरः शरधारास्ततो रामो रावणस्य धनुश्च्युताः दृष्ट्वैवापतिताः शीघ्रम् भल्लान् जग्राह सत्वरम् ताञ्छरौघांस्ततो भल्लैस्तीक्ष्णैश्चिच्छेद राघवः दीप्यमानान् महाघोरान् छरानाशीविषोपमान् राघवो रावणम् तूर्णम् रावणो राघवम् तथा अन्योन्यम् विविधैस्तीक्ष्णैः शरवर्षैर्ववर्षतुः चेरतुश्च चिरम् चित्रम् मण्डलम् सव्यदक्षिणम् बाणवेगात् समुत्क्षिप्तावन्योन्यमपराजितौ तयोर्भूतानि वित्रेषुर्युगपत्सम्प्रयुध्यतोः रौद्रयोः सायकमुचोर्यमान्तकनिकाशयोः सततम् विविधैर्बाणैर्बभूव गगनम् तदा घनैरिवातपापाये विद्युन्मालासमाकुलैः गवाक्षितमिवाकाशम् बभूव शरवृष्टिभिः महावेगैः सुतीक्ष्णाग्रैर्गृध्रपत्रैः सुवाजितैः शरान्धकारमाकाशम् चक्रतुः परमम् तदा गतेस्तम् तपने चापि महामेघाविवोत्थितौ तयोरभून्महायुद्धमन्योन्यवधकाङ्क्षिणोः अनासाद्यमचिन्त्यम् च वृत्रवासवयोरिव
उभौ हि परमेश्वासावुभौ युद्धविशारदौ उभावस्त्रविदाम् मुख्यावुभौ युद्धे विचेरतुः उभौ हि येन व्रजतस्तेन तेन शरोर्मयः ऊर्मयो वायुना विद्धा जग्मुः सागरयोरिव ततः संसक्तहस्तस्तु रावणो लोकरावणः नाराचमालाम् रामस्य ललाटे प्रत्यमुञ्चत रौद्रचापप्रयुक्ताम् ताम् नीलोत्पलदलप्रभाम् शिरसाधारयद्रामो न व्यथामभ्यपद्यत अथ मन्त्रानपि जपन् रौद्रमस्त्रमुदीरयन् शरान् भूयः समादाय रामः क्रोधसमन्वितः मुमोच च महातेजाश्चापमायम्य वीर्यवान् तान् शरान् राक्षसेन्द्राय चिक्षेपाच्छिन्नसायकः ते महामेघसङ्काशे कवचे पतिताः शराः अवध्ये राक्षसेन्द्रस्य न व्यथाञ्जनयंस्तदा पुनरेवाथ तम् रामो रथस्थम् राक्षसाधिपम् ललाटे परमास्त्रेण सर्वास्त्रकुशलोऽभिनत् ते भित्त्वा बाणरूपाणि पञ्चशीर्षा इवोरगाः श्वसन्तो विविशुर्भूमिम् रावणप्रतिकूलिताः निहत्य राघवस्यास्त्रम् रावणः क्रोधमूर्च्छितः आसुरम् सुमहाघोरमस्त्रम् प्रादुश्चकारसः सिंहव्याघ्रमुखांश्चापि कङ्ककोकमुखानपि गृध्रश्येन मुखांश्चापि शृगालवदनांस्तथा ईहामृगमुखांश्चापि व्यादितास्यान् भयावहान् पञ्चास्यान् लेलिहानांश्च ससर्ज निशितान् शरान् शरान् खरमुखांश्चान्यान् वराहमुखसंश्रितान् श्वानकुक्कुटवक्त्रांश्च मकराशीविषाननान् एतांश्चान्यांश्च मायाभिः ससर्ज निशितान् शरान् रामम् प्रति महातेजाः क्रुद्धः सर्प इव श्वसन् आसुरेण समाविष्टः सोऽस्त्रेण रघुपुङ्गवः ससर्जास्त्रम् महोत्साहम् पावकम् पावकोपमः अग्निदीप्तमुखान् बाणांस्तत्र सूर्यमुखानपि चन्द्रार्धचन्द्रवक्त्रांश्च धूमकेतुमुखानपि ग्रहनक्षत्रवर्णांश्च महोल्कामुखसंस्थितान् विद्युज्जिह्वोपमांश्चापि ससर्ज विविधान् शरान् ते रावणशराघोरा राघवास्त्रसमाहताः विलयम् जग्मुराकाशे जघ्नुश्चैव सहस्रशः तदस्त्रम् निहतम् दृष्ट्वा रामेणाक्लिष्टकर्मणा हृष्टानेदुस्ततः सर्वे कपयः कामरूपिणः सुग्रीवाभिमुखा वीराः सम्परिक्षिप्य राघवम् ततस्तदस्त्रम् विनिहत्य राघवः प्रसह्य तद्रावणबाहुनिःसृतम् मुदान्वितो दाशरथिर्महात्मा विनेदुरुच्चैर्मुदिताः कपीश्वराः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 19तमः सर्गः।